श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डम् एकोनविंशः सर्गः। पितृसन्तोषणान् नान्यदास्त मम कर्तव्यमतः कौसल्यामापृच्छ सीतामनुनीयाध्यैवाः वनं प्रवेक्ष्यामिति प्रतिज्ञाय शोकाकुलेक्षणेन लक्ष्मणेनानुगम्यमानो रामः कौसल्यान्तःपुरं प्रविवेश। तदप्रियममित्रघ्नो वचनं मरणोपमं श्रुत्वा न विव्यथे रामः कैकेयीं चेदमब्रवीत्। एवमस्तु गमिष्यामि वनं वस्तुमहं त्वितः जटाचीरधरो राज्ञ प्रतिज्ञाम् अनुपालयन्। इदं तु ज्ञातुमिच्छामि किमर्थं मां महीपतिः नाभिनन्दति दुर्धर्षो यथा पूर्वमरिन्दमः। मन्युर्न च त्वया कार्यो देवी भ्रूमि तवाग्रतः। यास्यामि भव सुप्रीता वनं क्षीरजटाधरः हितेन गुरुणा पित्रा कृतज्ञेन नृपेण च नियुज्यमानो विश्रद्धः किं न कुर्यामहं प्रियम्। अलीकं मानसं त्वेकं हृदयं दहते मम स्वयं यन्नाह मां राजा भरतस्याभिषेचनम्। अहं हि सीतां राज्यं च प्राणानिष्ठां धनानि च हृष्टो भ्रात्रे स्वयं दद्यां भरताय प्रचोदितः। किं पुनर्मनुजेन्द्रेण स्वयं पित्रा प्रचोदितः। तव च प्रियकामार्थं प्रतिज्ञामनुपालयन् तदाश्वासय हीमन्तं किं त्विधं यन्महीपतिः। वसुधा सक्तनयनो मन्दमश्रूणि मुञ्चति वसुधामसक्तनयनो मन्दमश्रूणि मुञ्चति। गच्छन्तु तैवानयितुं दूता शीघ्रजवैर्हयैः भरतं मातुलकुला दद्यैव नृपशासनान्। दण्डकारण्यमेषोऽहं गच्छाम्येव हि सत्वरः। अविचार्य पितुर्वाक्यं समावस्तुं चतुर्दश। साहृष्टा तस्य तद्वाक्यं श्रुत्वा रामस्य कैकयी प्रस्थानं श्रद्धधानासा त्वरयामास राघवम्। एवं भवतु यास्यन्ति दूता शीघ्रजवैहयैः भरतं मातुलकुलादिहावर्तयितुं नराः। तव त्वहं क्षमं मन्ये नोत्सुकस्य विलम्बनं। राम तस्मादितक्षीघ्रं वनं त्वं गन्तुमर्हसि। व्रीडान् वितः स्वयं यच्च नृपस्त्वां नाभिभाषते। नैतत्किञ्चिन्नरश्रेष्ठ मन्युरेषोपनीयतां। यावत् त्वं न वनं यातः पुरादस्मात् अस्मादतित्वरन् पिता तावन्न ते राम स्नास्यते भोक्ष्यतेऽपि वा। कष्टमिति निःश्वस्य राजा शोकपरिप्लुतः मूर्छितो न्यपतत् तस्मिन् पर्यङ्के हेमभूषिते। रामोऽप्युत्ताप्य राजानं कैकेयभिप्रचोदितः कषयेव हतो वाजी वनं गन्तुं कृतत्वरः। तदप्रियमनार्याया वचनं दारुणोदयग् श्रुत्वा गतव्यथो रामः कैकेयीं वाक्यमब्रवीत्। नाहमर्थपरो देवी लोकमावस्तु मुत्सहे विद्धि मामृषि
ऋषिभिस्तुल्यं विमलं धर्ममास्थितं यत्तत् तत्र भवतः किञ्चित् शक्यं कर्तुं प्रियं मया प्राणानपि परित्यज्य सर्वथा कृतमेव तत् न्यह्यतो धर्मचरणम् किञ्चिदस्ति महत्तरं यथा पितरि शुश्रूषा तस्य वा वचनक्रिया अनुक्तोऽप्य यत्र भवता भवत्या वचनादहं वने वत्स्यामि विजने वर्षाणीह चतुर्दश न नूनं मयि कैकेयी किञ्चिदाशंससे गुणान् यद्राजानम अवोचस्त्वं ममेश्वरतरा सति यावन्मातरमापृच्छे सीतां चानुनयाभ्यहं ततोभ्यैव गमिष्यामि दण्डकानां महत्वनम् भरतः पालयेत् राज्यं शुश्रूषेश्च पितुर्यथा तथा भवत्या कर्तव्यं स हि धर्मः सनातनः रामस्य तु वचः श्रुत्वा भृशं दुःखगतः पिता शोकादशक्नुवक्तुं प्ररुरोधमहात्मनं वन्दित्वा चरणौ राज्ञो विसंज्ञस्य पितुस्तदा कैकेय्याश्चाभ्यनार्याया निष्पपात महाद्युतिः स रामः पितरं कृत्वा कैकेयीं च प्रदक्षिणं निष्क्रम्यान्तः पुरात् तस्मात् स्वं ददर्श सुहृज्जनम् तं बाष्परिपूर्णाश्च पृष्ठतोऽनुजगामः लक्ष्मणः परमक्रुद्धः सुमित्रानन्दवर्धनः अभिषेचनिकं भाण्डं कृत्वा रामः प्रदक्षिणं शनैर्जगाम सापेक्षो दृष्टिं तत्रा विचालयन् न चास्य महतीं लक्ष्मीं राज्यपनाशोपकिकर्षति लोककान्तस्य कान्तत्वाच्छीतरश् मेरिवक्षयः नवनं गन्तु कामस्य त्यजतश्च वसुन्धरां लोकातिगस्त्येव लक्ष्यते चित्तविक्रियां प्रतिषिध्य शुभं छत्रं व्यजने च स्वलङ्कृते प्रतिषिध्य शुभं छत्रं व्यजने च स्वलङ्कृते विसर्जयित्वा स्वजनं रथं पौरांस्तथा जनान् धारयन् मनसा दुःखम् इन्द्रियाणि निगृह्य च प्रविवेशात्मवान् वेश्म मातुरप्रियशंसिवान् सर्वोऽप्यभिजनः श्रीमान् श्रीमतः सत्यवादिनः नालक्षयत रामस्य कञ्चिदाकारमानने उचितं च महाबाहुर्न जहौ हर्षमात्मवान् शारदसमुदीर्नाशुश्चन्द्रस्तेजयिवात्मजं वाचा मधुरया रामः सर्वं सम्मानयञ्जनम् मातुः समीपं धर्मात्मा प्रविवेश महायशाः तं गुणैः समतां प्राप्तो भ्राता विपुलविक्रमः सौमित्रिरनु वव्राज धारयन् दुःखमात्मजम् प्रविश्य वेश्मातिभृशं सुमुदायुतं समीक्ष्यतां चार्तविपत्तिमागतां न चैव रामोऽत्र जगामविक्रियां सुहृज्जनयात्मविपत्तिशङ्कया इत्याशे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे एकोनविंशः सर्गः।